क्लैव्यम् मास्मगमः पार्थ नैतत्त्वै उपपद्यते क्षुद्रम् हृदय दौर्बल्यम् यत्त्वोत्तिष्ठ परन्तप। హైందవీ వారి ఆధ్వర్యంలో శతశ్లోక యువగీతలోని 100 భగవద్గీత శ్లోకాలను నేర్చుకునే ప్రయత్నం చేస్తున్నాము. అందులో భాగంగా 2వ రోజు 5వ శ్లోకము నుండి 8వ శ్లోకం వరకు సాధన చేద్దాము. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. ఓం శ్రీకృష్ణ పరబ్రహ్మణే నమః. శ్రీమద్భగవద్గీత శ్రీమద్భగవద్గీత శ్రీభగవానువాచ अशोच्यानन्वशोचस्त्वम् प्रज्ञावादांश्च भाषसे गतासो न गतासूंश्च नानुशोचन्ति पण्डिताः अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासो न गतासूंश्च नानुशोचन्ति पण्डिताः गतासो न गतासूंश्च नानुशोचन्ति पण्डिताः अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासो न गतासूंश्च नानुशोचन्ति पण्डिताः अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासो न गतासूंश्च नानुशोचन्ति पण्डिताः देहि नोऽस्मिन् यथा देहे देहि नोऽस्मिन् यथा देहे कौमारं यौवनञ्जरा कौमारं यौवनञ्जरा तथा देहान्तरः प्राप्तिः तथा देहान्तरः प्राप्तिः धीरस्तत्र न मुह्यति धीरस्तत्र न मुह्यति देहि नोऽस्मिन् यथा देहे कौमारं यौवनञ्जरा देहि नोऽस्मिन् यथा देहे कौमारं यौवनञ्जरा तथा देहान्तरः प्राप्तिर्धीरस्तत्र न मुह्यति तथा देहान्तरः प्राप्तिर्धीरस्तत्र न मुह्यति देहि नोऽस्मिन् यथा देहे कौमारं यौवनञ्जरा तथा देहान्तरः प्राप्तिर्धीरस्तत्र न मुह्यति देहि नोऽस्मिन् यथा देहे कौमारं यौवनञ्जरा
तथा देहांतर प्राप्तिर्धीरस्तत्र न मुष्यति यम हि न व्यथयन्तेते यम हि न व्यथयन्तेते पुरुषं पुरुषर्षभा पुरुषं पुरुषर्षभा समदुःख सुखं धीरम् समदुःख सुखं धीरम् सोमृतत्वाय कल्पते सोमृतत्वाय कल्पते यम हि न व्यथयन्ते ते पुरुषं पुरुषर्षभा यम हि न व्यथयन्ते ते पुरुषं पुरुषर्षभा समदुःख सुखं धीरम् सोमृतत्वाय कल्पते समदुःख सुखं धीरम् सोमृतत्वाय कल्पते यम हि न व्यथयन्ते ते पुरुषं पुरुषर्षभा समदुःख सुखं धीरम् सोमृतत्वाय कल्पते यम हि न व्यथयन्ते ते पुरुषं पुरुषर्षभा समदुःख सुखं धीरम् सोमृतत्वाय कल्पते मासांसि जीर्णानि यथा विहाय वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि अन्यानि संयाति नवानि देहि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति अनिदेहि।